इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः जतिन शर्मा। आदौ मुख्यवार्ताः। केन्द्रे राष्ट्रिय लोकतान्त्रिक गठबन्धनस्य 11 वर्षपूर्त्यवसरे श्रीमोदिना निर्धनानां कल्याणाय स्वप्रशासनस्य समर्पणं कारुण्यञ्च वर्णितम्। राष्ट्रपतिना द्रौपदी मुर्मू वर्यया विश्व पर्यावरण दिवसावसरे हरित भविष्य कामनया सामूहिक कार्याचरणाय बलं प्रदत्तं। सहैव प्रधानमन्त्रिणः नरेन्द्रमोदिनः नेतृत्वे दिल्ल्यां विशेष वृक्षारोपणाभियानं सुसम्पन्नम्। आतंकवाद सम्बद्ध प्रकरणमालक्ष्य राष्ट्रियान्वेषणाभिकरणेन जम्मूकश्मीरस्य 32 स्थानेषु अन्वेषणं कृतम्। भारतं समेत्य विश्वस्य लक्षाधिकाः जनाः अद्य सऊदी अरब देशे हजयात्रां कुर्वन्तः सन्ति। अमेरिकी राष्ट्रपतिः डोनाल्ड ट्रम्पः राष्ट्रियसुरक्षायाः जनसुरक्षायाश्च समाह्वानानि उद्दिश्य 12 देशानां नागरिकाणाम् अमेरिकादेशे प्रवेशं प्रतिबन्धितवान्। इण्डोनेशिया ओपन बैडमिण्टन प्रतिस्पर्धायां चिराग शेट्टी सात्विक साईराज रंकीरेड्डी इत्येतौ भारतीययुगलौ स्पर्धायाः प्रागुपान्त्यचक्रे प्रविष्टवन्तौ। अपि च फ्रेंच ओपन टेनिस प्रतिस्पर्धायाम् अद्य सायं महिला एकलवर्गीयोपान्त्यचक्रे आर्यना सबालेंका इगा स्विएटेक इत्येतां सम्मुखीकरिष्यति। अपरत्र कोको गॉफ इत्यस्याः प्रतिस्पर्धा लोइस बोयसन इत्येतां विरुध्य भविष्यति। अथ वार्ताः विशदीकृत्य। प्रधानमन्त्रिणा नरेन्द्रमोदिना निर्धनानां कल्याणाय स्वप्रशासनस्य समर्पणं कारुण्यञ्च वर्णितम्। केन्द्रे राष्ट्रिय लोकतान्त्रिक गठबन्धनस्य 11 वर्षपूर्त्यवसरे श्रीमोदिना जनानां निर्धनतां दूरीकर्तुं सहैव नागरिकाणां सशक्तीकरणाय सर्वकारस्य परिवर्तनात्मक प्रयासाः प्रकाशिताः। प्रधानमन्त्रिणा श्रीनरेन्द्रमोदिना एकं चलच्चित्रसन्देशं प्रदर्शयन् पर्यावरणस्य संरक्षणे क्रियमाणाः प्रयासाः प्रशंसिताः। प्रकृति रक्षति रक्षिता, अर्थात जो प्रकृति की रक्षा करते हैं प्रकृति उनकी रक्षा करती है। पर्यावरण में संतुलन ये हमारी पुरातन परंपरा का एक अहम हिस्सा है। हमारे यहाँ कहा गया है यत् पिंडे तद ब्रह्मांड, यानी जो पिंड यानी जीव में है वही ब्रह्मांड में है। एकस्मिन् सामाजिकान्तर्जालीय सन्देशे श्रीमोदिना प्रधानमन्त्री आवास योजना, प्रधानमन्त्री उज्ज्वला योजना, जनधन योजना, आयुष्मान भारत योजना इत्यादयः उदाहृताः। तेन सबलं प्रोक्तं यत् एताभिः योजनाभिः आवासस्य, स्वच्छपाकेन्धनस्य, वित्तालयसेवाः, स्वास्थ्यसेवायाश्च गुणवत्ता वर्धिष्यते। श्रीमोदी 25 कोटितोऽप्यधिकेभ्यः जनेभ्यः निर्धनतां पराजयितुम् एतेषाम् उपक्रमाणां भूमिकां प्रकटितवान्। सः समावेशी आत्मनिर्भर भारतस्य निर्माणार्थं सर्वकारस्य प्रतिबद्धतां पुनः प्रकाशितवान्, यत्र प्रत्येकनागरिकः गौरवेण जीवितुम् अवसरं प्राप्स्यति। अद्य विश्व पर्यावरण दिवसावसरे नवदिल्ल्याः भगवान् महावीर वनस्थली उद्याने प्रधानमन्त्रिणः नरेन्द्रमोदिनः नेतृत्वे विशेष वृक्षारोपणाभियानं सुसम्पन्नम्। एक पेड़ मां के नाम इत्यस्योपक्रमस्यान्तर्गतं श्रीमोदिना अश्वत्थवृक्षारोपणं कृतम्। अरावली हरित प्राचीर परियोजनायाः अंगत्वेन एतद् वृक्षारोपणम् अभवत्, यस्योद्देश्यम् अरावली पर्वतस्य 700 किलोमीटर परिमितस्य पुनर्नवीनीकरणम् इत्यस्ति। परियोजनायाः उद्देश्यं दिल्ली, राजस्थान, हरियाणा, गुजरातादीनां 4 राज्यानां 29 मण्डलेषु अरावली पर्वतश्रेण्याः परितः 5 किलोमीटर पर्यन्तं हरिताच्छादन प्रसारणम् इत्येतद् वर्तते। सहैव वनीकरणेन, पुनर्नवीनीकरणेन, जलनिकायानां पुनर्स्थापनेन च अरावल्याः जैव विविधतां वर्धयितुं शक्यते। एतैः पदक्षेपैः क्षेत्रस्य मृदा उर्वरकता, जलस्य उपलब्धता, जलवायु प्रतिरोधक क्षमता च परिष्कृता भविष्यति। एताभिः परियोजनाभिः स्थानीयजनेभ्यः वृत्त्यावसराः उपलप्स्यन्ते। अस्मिन्नवसरे प्रधानमन्त्री श्रीमोदी दिल्ली सर्वकारस्य स्थायी परिवहन परिकल्पनायाः अन्तर्गतं 200 विद्युत बसयानेभ्यः हरितध्वजं प्रदर्शितवान्। विश्व पर्यावरण दिवसावसरे राष्ट्रपति द्रौपदी मुर्मुः, उपराष्ट्रपतिः जगदीप धनखडः, प्रधानमन्त्री नरेन्द्र मोदी च स्वसंकल्पं सुदृढीकर्तुं ग्रहस्य रक्षणार्थं च नागरिकाणाम् आह्वानं कृतवन्तः।
आतंकवाद सम्बद्ध प्रकरणमालक्ष्य राष्ट्रियान्वेषणाभिकरणं जम्मूकश्मीरस्य 32 स्थानेषु अन्वेषणं कुर्वदस्ति। पुलवामा, कुलगाम, शोपियान, बारामुल्ला, कुपवाड़ा मण्डलेषु अन्वेषणं प्रचलति। आतंकवादस्य षड्यन्त्रप्रकरणे विभिन्नानाम् आतंकवादी संगठनानां कार्यकर्तॄणां विरुद्धं प्राप्तसूचनायाः आधारेण प्रातःकालादेव अन्वेषणं जायमानमस्ति। संस्कृतवार्तायाः प्रकरणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज़ ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि समुपलब्धो भविष्यति। प्रधानमन्त्री नरेन्द्रमोदी श्वः जम्मूकश्मीरस्य यात्रावधौ उधमपुर श्रीनगर बारामुल्ला रेल लिंक परियोजनां राष्ट्राय समर्पयिष्यति। आकाशवाण्या वार्ताविभागेन सह संवादक्रमे रेलवे परिषदः कार्यकारी निदेशकेन दिलीप कुमारेण कथितं यत् प्रधानमन्त्री अवसरेऽस्मिन् चेनाब सेतोः अंजी सेतोश्चापि उद्घाटनं विधास्यति। जो प्रोजेक्ट है इसमें कई टनल्स हैं, ब्रिजेज हैं। जो टनल्स है उसमें से एक टनल जो है टनल T50 उसकी लंबाई जो है वो 13 किलोमीटर के आसपास है, जबकि जो चिनाब ब्रिज है वह अपने आप में काफी महत्वपूर्ण है। यह दुनिया का सबसे ऊंचा आर्क ब्रिज है और हमारे इंजीनियरों ने इसको बनाया है, तो ये पूरे देश के लिए गर्व की बात है। इंजीनियरिंग का जो मार्वल है वह भारत देश में बन करके तैयार हुआ है। इसके अलावा इस प्रोजेक्ट में अंजी खड़े ब्रिज भी है, जो कि भारत का पहला रेलवे का कहिए केबल स्टेड ब्रिज है। जलाप्लावेन प्रभाविते सिक्किम राज्ये वर्षाव्यवधानात् चटेन नगरात् पर्यटकानां निष्कासनं स्थगितम्। अद्य प्रातःकाले MI-17 उदग्रविमानयोः प्रस्थानं सफलतया सुसम्पन्नम्, यत्र नवोत्तरैकशत पर्यटकेषु 63 पर्यटकाः चटेन नगरात् पाक्योंग ग्रीनफील्ड विमानस्थानकं प्रति प्रापिताः। असम राज्ये अविरामवृष्ट्या नदीनां जलस्तरं निरन्तरं प्रवर्धते, येन नूतनक्षेत्राणि जलमग्नानि भवन्ति। अतः जलाप्लावस्य स्थितिः गभीरा एव वर्तते। 29 मण्डलेषु 6 लक्षाधिकाः जनाः 1,200 ग्रामाश्च प्रभाविताः सन्ति। वर्षासम्बद्धघटनाभिः मृतकानां संख्या 14 यावत् अभवत्। अद्यापि सप्तमे दिने असम राज्ये तीव्रजलप्रलयस्य स्थितिः वर्तते। ब्रह्मपुत्र, बराक, बुरही, दिहिंग, कोपिली, सोनई, कटखलादयः सहायक नद्यः संकटस्तरात् उपरि प्रवहन्ति। असम राज्यस्य आपत्प्रबन्धन प्राधिकरणानुसारं 90,100 उद्धारशिविरेषु 41,000 जनाः सन्ति। राज्ये विभिन्नेषु स्थानेषु मार्ग रेल नौकासेवाः बाधिताः। इदानीं भारतीय ऋतुविभागेन सम्पूर्णे राज्ये एकान्तस्थानेषु वज्रपातेन सह वृष्टेः सञ्चेतना प्रसारिता। अरुणाचल प्रदेशे निरन्तरं प्रचण्डवृष्ट्या सामान्यजीवनं बाधितं जातं। राज्ये 33,000तोऽप्यधिकाः जनाः प्रभाविताः। आकस्मिक जलप्रलयेन भूस्खलनेन च मार्गावरोधाः उत्पन्नाः, येन बहवः आन्तरिकग्रामाः विच्छिन्नाः अभवन्। भारतस्य ऋतुविभागेन अद्य पूर्वोत्तरभारते प्रचण्डवृष्टिः सहैव आगामि 7 दिवसेषु च क्षेत्रे वर्षायाः पूर्वानुमानं प्रख्यापितम्। वार्षिक हज यात्रायाः महत्वपूर्ण संस्कारस्य वुकुफ ए अरफात इत्यस्य आचरणार्थम् अद्य विश्वस्य लक्षाधिकाः मुस्लिम जनाः मक्का समीपे अराफात उद्याने एकत्रिताः अभवन्। धु अल हिज्जाह इत्यस्य 9मे दिने आचरितः अराफात दिवसः तीर्थयात्रानुभवस्य पराकाष्ठां प्रतिबिम्बयति, यत्र प्रतिभागिनः मध्याह्नात् सूर्यास्तपर्यन्तं तस्मिन् स्थले एकत्रिताः भवन्ति, यत्र पैगम्बर मोहम्मदः अन्तिम प्रवचनं प्रदत्तवान्। अमेरिकी राष्ट्रपति डोनाल्ड ट्रम्पः राष्ट्रियसुरक्षायाः जनसुरक्षायाश्च समाह्वानानि उद्दिश्य अफगानिस्तान, म्यांमार, चाड, कांगो गणराज्य, इक्वेटोरियल गिनी, इरिट्रिया, हैटी, ईरान, लीबिया, सोमालिया, सूडान, यमन इत्येतादृशां 12 देशानां नागरिकाणाम् अमेरिकादेशे प्रवेशं पूर्णतया प्रतिबन्धितवान्। इंडोनेशिया ओपन बैडमिंटन प्रतिस्पर्धायां चिराग शेट्टी, सात्विक साईराज, रंकीरेड्डी इत्येतौ भारतीययुगलौ स्पर्धायाः प्रागुपान्त्यचक्रे प्रविष्टवन्तौ। फ्रेंच ओपन टेनिस प्रतिस्पर्धायाम् अद्य सायं महिला एकलवर्गीयोपान्त्यचक्रे आर्याना सबालेंका इगा स्विएटेक इत्येतां सम्मुखीकरिष्यति। अपरत्र कोको गॉफ इत्यस्याः प्रतिस्पर्धा लोइस बॉयसन इत्येतां विरुध्य भविष्यति। इति वार्ताः।